കനകഥാര സ്ത്രോത്രം ശ്രീശങ്കരൻ സ്വർണത്തുമനയിലുള്ളവർക്ക് സ്വർണ നെല്ലിക്കാൻ വർഷിച്ചു കൊടുത്തു എന്ന് വിശ്വസിക്കുന്ന സ്ത്രോത്രം തമാലം मम मङ्गलदेवताय मुक्ता मुहुर्विददतिवदने मुरारे प्रेमत्रव यता यतानि गे मालाचोर्म तु महोत्पलेया सा मे श्रियं दिश आमी पक्ष्मनेत्रं मम कुजङ्गशयाङ्गनाय बाहुन्दरे मधुजिदश्रितकौस्तुभेया हारावलीव हरिनीलमयी विवादी कामप्रदा भगवतो वि कडाक्षमाला कल्याणमाहवधु मे कमलालया हनीयमूर्ती भद्राणि मे दिशतु मार्गवनन्दनाय प्राप्तं पदं प्रथमखलु यत्प्रभावात् माङ्गल्यवाजिमधुमादिनिमन्मथेन मय्यावदे तदिह मन्धरमीक्षणार्थं मन्दालसञ्चमगरालयकन्यकाय विश्वमरेन्द्रपदविभ्रमदानदक्षम् आनन्दहेदुरदिगं मुरविद्विषो वि ईषन्निषीदतुमीक्षणमीक्षणार्थम् इच्छना इन्दीवरोदरसहोदरमिन्दिराय इष्टविशिष्टमदयो पुष्टिं कृषिष्टमम पुष्टरविष्टराय दद्यायनुपवनो द्रिविणाम्बुधार अस्मिन्न किञ्जनविहङ्गशिशौ विश

वल्लभायै नमोऽस्तु नालीगनिपाननायै नमोऽस्तु दुग्तो जन्मभूम्यै नमोस्तु सोमामृतसोदरायै नमोऽस्तु नारायणवल्लभायै नमोऽस्तु हेमाम्बुजपीडि युधवल्लभायै नमोस्तु देव्यै भृगुनन्द जवल्लभायै सम्बत्कराणि सकलेन्द्रियनन्दनानि साम्राज्यदानि विभवानि सरोरुहाक्षी त्वद्वन्दनानि दुरिदाहरणोद्युतानि वामेव मादयनिशं कलयन्तु मान्ये यत्कडाक्षसमुपासनाविधि सेवकस्य सकलार्थसम्पद सन्दनो दिवचनाङ्गमानसैरीहृदये भजे सरसिजनिलये सरोजहस्ते धमां शुभपे गन्धमाल्यशोभे भगवति हरिवल्लभे मनोज्ञे त्रिभुवनगरी प्रसीद मह्यम् ईर्घस्तिभिकनकुम्भमुहावसृष्ट सर्वाहिनी तुलादाङ्गीं प्रामि जगतां जननिषा लोगाधिनाथगृहिणी अमृताक्तिपुत्री कमले कमलाक्षवल्लभे त्वं कमलापूरतरंगि अवलोकय मामय किञ्जनानां प्रथमं पात्रमकृत्रिमं दयाया देवी प्रसीदा जगदीश्वरिलोकमाता <ěl> कल्याणगात्रिकमलक्षणजीवनाथे दारिद्र्यं जगं माम् आलोकैरप्रतिदिनं सदरै गाङ्गै स्तुवन्तिये स्तुभिरन्मुभिरनख्वं त्रयिं मयिं त्रिभुवनमादरं ु विबुधः पाविदाश्रया